इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। भारत न्यूजीलैंड देशौ मुक्त व्यापार सन्धिं घोषितवन्तौ। प्रधानमन्त्रिणा उक्तं यत् पञ्चवर्षेषु द्वैपाक्षिक व्यापारं द्विगुणीकर्तुं सन्धिः मञ्चं स्थापयिष्यति। वाणिज्योद्योगमन्त्रिणा पीयूष गोयलेन भणितं यत् अयं व्यवहारः कृषकाणाम्, उद्यमशीलानां, छात्राणां, महिलानां, नवप्रवर्तकानां च कृते अवसरान् आनेष्यति। प्रशासनेन स्पष्टीकृतं यत् अरावली क्षेत्रे नगरीकरणस्य सर्वकारस्य कापि योजना नास्ति। तस्य एकमात्र लक्ष्यम् अस्याः श्रेण्याः संरक्षणे अस्ति। बांग्लादेशस्य अल्पसंख्यक संघटनानां नेतारः आरोपितवन्तः यत् अन्तरिम सर्वकारः अल्पसंख्यकान् लक्ष्यीकृत्य हिंसा, हत्या, उत्पीडनं च निवारयितुम् असफलः अभवत्। अपि च भारतं विश्व स्वास्थ्य संघटनं च वैश्विक स्वास्थ्य मानकेषु पारम्परिक चिकित्सायाः एकीकरणार्थं प्रमुखं पदक्षेपं स्वीकृतवन्तौ। नवदिल्ल्यां द्विदिवसीय तान्त्रिक परियोजना सभायाः आयोजनं कृतवन्तौ। अथ वार्ताः विस्तरेण। भारत न्यूजीलैंड देशौ ऐतिहासिकं परस्पर लाभप्रदं च मुक्त व्यापार समन्वयं सफलतया सम्पन्नं कृतवन्तौ। अद्य प्रधानमन्त्रिणा नरेन्द्र मोदिना न्यूजीलैंड देशस्य प्रधानमन्त्रिणा क्रिस्टोफर लक्सन इत्यनेन च सह एतद् घोषितम्। श्रीमोदी अद्य श्रीलक्सन इत्यनेन सह दूरभाषया वार्तालापं कृतवान्। अस्मिन् वर्षे मार्च मासे श्रीलक्सन इत्यस्य भारतयात्रायाः समये वार्तालापस्य आरम्भः अभवत्। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् भारत न्यूजीलैंड देशयोः मध्ये FTA इत्यनेन आगामिषु 5 वर्षेषु द्वैपाक्षिक व्यापारं द्विगुणीकर्तुं मञ्चः निर्मितः अस्तीति। सामाजिकान्तर्जालीये सन्देशे श्रीमोदी अवदत् यत् भारत न्यूजीलैंड देशयोः सहभागित्वं नूतनम् औन्नत्यं प्राप्नुयादिति। सः अवदत् यत् भारतं न्यूजीलैंड देशात् विविध क्षेत्रेषु प्रायः 200 कोटि रूप्यकाणां निवेशानां स्वागतं करोति। सामाजिकान्तर्जालीये सन्देशे श्रीलक्सनेन निर्णयस्य प्रशंसा कृता। भारताय प्रत्यक्ष निर्यातस्य शुल्कं 95% यावत् न्यूनीकर्तुं भारत न्यूजीलैंड देशयोः मध्ये ऐतिहासिक व्यापार व्यवहारः इति सः वर्णितवान्। Today is a big day for New Zealand. आज न्यूजीलैंड के लिए एक बड़ा दिन है। हमने भारत के साथ मुक्त व्यापार समझौते को अंतिम रूप दिया है। ये वर्षों की मेहनत के बाद हासिल की गई एक ऐतिहासिक उपलब्धि है। इस समझौते के तहत 95% निर्यात पर शुल्क हटाए जाएंगे, जिससे दुनिया की सबसे तेजी से बढ़ती अर्थव्यवस्थाओं में से एक भारत के 1.4 अरब उपभोक्ताओं के बड़े बाजार तक पहुँच मिलेगी। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् केन्द्रीय वाणिज्योद्योग मन्त्री पीयूष गोयलः अवदत् यत् FTA इत्यनेन कृषकाणाम्, उद्यमशीलानां, छात्राणां, महिलानां, नवप्रवर्तकानां च कृते व्यापारस्य निर्माणं कृत्वा विविधाः अवसराः निर्मिताः भविष्यन्ति। श्रीगोयलः दृढतया उक्तवान् यत् FTA इतीदं विश्वस्य भूराजनीतेः विषये भारतस्य वर्धमानं सामरिकं महत्त्वं प्रतिबिम्बयति। FTA द्वारा प्रदत्तेन दृढ विश्वासस्य आधारेण उभौ प्रधानौ अग्रिमेषु 5 वर्षेषु द्वैपाक्षिक व्यापारं द्विगुणीकर्तुं तथा अग्रिमेषु 15 वर्षेषु न्यूजीलैंड देशात् भारते 200 कोटि रूप्यकाणां निवेशानां विश्वासं प्रकटितवन्तौ। पर्यावरण वन ऋतुदशा परिवर्तन मन्त्री भूपेन्द्र यादवः स्पष्टीकृतवान् यत् अरावली क्षेत्रे नगरीकरणस्य सर्वकारस्य कापि योजना नास्ति। तस्य एकमात्रं ध्यानं लक्ष्यं च अस्याः श्रेण्याः संरक्षणे अस्ति। नवदिल्ल्यां वार्ताहरान् सम्बोधयन् श्री यादवः अवदत् यत् फुलेरा, अजमेर, उदयपुर, बूंदी इत्यादीनि अनेकानि नगराणि पूर्वमेव अरावली प्रदेशे स्थितानि सन्ति, यत्र जनाः बहुकालेभ्यः निवसन्तः सन्ति। सः अवदत् यत् सर्वोच्च न्यायालयेन अरावल्याः संरक्षितक्षेत्राणि परिभाषितानि सन्ति। श्री यादवः अवदत् यत् परिभाषायाः आधारेण राज्यानि कठोरनियमानां निर्माणं कर्तुं शक्नुवन्ति। मन्त्रिणा उक्तं यत् प्रायः 90% क्षेत्रेषु खननकार्याणि न सम्भवन्ति।
अरावली और अरावली रेंज को जियोलॉजिकल सर्वे ऑफ इंडिया, फॉरेस्ट सर्वे ऑफ इंडिया और मिनिस्ट्री ऑफ एनवायरनमेंट, इनसे सर्वेयर ऑफ इंडिया, इन सबसे इनकी टेक्निकल कमेटी के माध्यम से जिस डेफिनेशन को निर्धारित किया है उसमें राज्यों को स्ट्रिक्टर रूल बनाने की आवश्यकता होगी और 90% पार्ट जो है उसमें तो आप माइनिंग एक्टिविटी से बाहर ही हो जाओगे। मैं आपको कोट अनकोट कह रहा हूं, कहीं भी कह देना 90% में तो माइनिंग हो ही नहीं सकती है। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः भारतं परिवर्तनाय परमाणु ऊर्जायाः सुस्थिर उपयोगः तथा उन्नति शान्तीति विधेयकं स्वीकृतवती, यत् संसदा शीतकाल सत्रावधौ स्वीकृतम्। विधेयकं नागरिक परमाणु क्षेत्र सम्बन्धान् सर्वाणि विधयः समाविशति, अपि च निज सहभागितायाः कृतेपि उद्घाटयति। अद्य राष्ट्रिय राजधान्यां दिल्ल्यां एनसीआर क्षेत्रे च सघन निहारकारणात् अनेकेषु विमानयानेषु रेलयानेषु च व्यवधानम् अभवत्। आकाशवाण्याः सह वार्तालापं कुर्वन् दिल्ली विमानस्थानकस्य एकः अधिकारी अवदत् यत् इन्दिरागान्धी अन्ताराष्ट्रिय विमानस्थानके न्यूनदृश्यतायाः कारणात् प्रायः 10 विमानयानानि निरस्तीकृतानि। भारतीय रेल विभागस्य दिल्ल्याः क्षेत्रीय विभागेन प्रोक्तं यत् अद्यैव दिल्लीं प्रति गम्यमानानाम् अनेकासां रेलयानानां गति अपि बाधिता। तत्र प्रोक्तं यत् प्रायः 17 रेलयानानि 3 होरा यावत् विलम्बानि जातानि। ऋतुविभागेन अद्य प्रातः रात्रौ च अल्पनिहारस्य स्थितेः सम्भावनापि प्रकटिता। राष्ट्रिय महिला आयोगेन एनसीडब्ल्यू इत्यनेन शक्ति स्कॉलर्स एनसीडब्ल्यू इत्यस्य युव शोध शिक्षावृत्ति कार्यक्रमस्य आरम्भः कृतः। आयोगः भारते महिला प्रभावितानां विषयेषु नीति अभिमुखी अनुसन्धानं कर्तुं युवछात्रेभ्यः शोधकर्तृभ्यश्च आवेदनपत्राणि आमन्त्रयति। 21तः 30 वर्षाणां नागरिकाणां कृते अध्येतावृत्तिः उद्घाटितास्ति। ये मान्यताप्राप्त संस्थया न्यूनातिन्यूनं स्नातक पदवीं धारयन्ति। एनसीडब्ल्यू इत्यनेन उक्तं यत् षण्मासस्य शोधाय चयनितानाम् अभ्यर्थिनां कृते 1 लाख रूप्यकाणां शोधानुदानस्य व्यवस्थास्ति। छात्राः अस्य मासस्य 31 दिनाङ्कपर्यन्तम् आवेदनपत्राणि प्रेषयितुं शक्नुवन्ति। बांग्लादेशस्य अल्पसंख्यक संघटनानां नेतारः मोहम्मद यूनुस इत्यस्य नेतृत्वे अन्तरिम सर्वकारः धार्मिक जातीय अल्पसंख्यकान् लक्ष्यीकृत्य हिंसा, हत्या, उत्पीडनं च निवारयितुम् असफलः अभवदिति अद्य ढाकानगरे अल्पसंख्यक एकता मोर्चा इत्यनेन आयोजिते मानवशृङ्खलायाः समये आरोपः कृतः। प्रवक्तारः उक्तवन्तः यत् अपर्याप्त अन्वेषणस्य न्यायस्य च अभावेन आगामि राष्ट्रिय निर्वाचनात् पूर्वं विशेषतः अल्पसंख्यक समुदायेषु व्यापकं भयमस्ति। श्रमिक सुरक्षा मञ्चः, श्रम मानव अधिकार समूहाः अपि दीपू चन्द्र दासस्य हत्यायाः त्वरित विचारार्थं मानव श्रृङ्खला निर्मितवन्तः। भारतं विश्व स्वास्थ्य संघटनं WHO च वैश्विक स्वास्थ्य मानकेषु पारंपरिक चिकित्सायाः एकीकरणार्थं प्रमुखं पदक्षेपं स्वीकृतवन्तौ। अस्मिन् विषये आयुष मन्त्रालयः तथा WHO इत्युभौ नवदिल्ल्यां द्विदिवसीय तान्त्रिक परियोजना सभायाः आयोजनं कृतवन्तौ। अन्ते मुख्यवार्ताः पुनः एकवारम्। भारत न्यूजीलैंड देशौ मुक्त व्यापार सन्धिं घोषितवन्तौ। प्रधानमन्त्रिणा उक्तं यत् 5 वर्षेषु द्वैपाक्षिक व्यापारं द्विगुणीकर्तुं सन्धिः मञ्चं स्थापयिष्यति। वाणिज्योद्योग मन्त्रिणा पीयूष गोयलेन भणितं यत् अयं व्यवहारः कृषकाणाम्, उद्यमशीलानां, छात्राणां, महिलानां, नवप्रवर्तकानां च कृते अवसरान् आनेष्यति इति वार्ताः।